भारभृत् कथितो योगी भारभृत् कथितो योगी भारभृत् कथितो योगी योगीशः सर्वकामदः योगीशः सर्वकामदः योगीशः सर्वकामदः आश्रमश्रमणः क्षामस् आश्रमश्रमणः क्षामस् आश्रमश्रमणः क्षामस् सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः दण्डो दमयिता दमः दण्डो दमयिता दमः अपराजितः सर्वसहो अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यस् सत्त्ववान् सात्विकः सत्यस् सत्त्ववान् सात्विकः सत्यस् सत्यधर्मपरायणः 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 अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः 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 विहाय स गतिर्ज्योतिस् विहाय स गतिर्ज्योतिस् विहाय स गतिर्ज्योतिस् सुरुचिर्हुतभुक् विभुः सुरुचिर्हुतभुक् विभुः सुरुचिर्हुतभुक् विभुः रविर्विरोचनः सूर्यस् रविर्विरोचनः सूर्यस् रविर्विरोचनः सूर्यस् सविता रविलोचनः सविता रविलोचनः सविता रविलोचनः अनन्तो हुतभुग् वियुजि हुतभुग् भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः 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 कपिलः कपिलव्ययः कपिलः कपिलव्ययः कपिलः कपिलव्ययः स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री अरौद्रः कुण्डली चक्री अरौद्रः कुण्डली चक्री विक्रम्यूर्जित शासनः विक्रम्योर्जित शासनः विक्रम्योर्जित शासनः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः विद्वत्तमो
पुण्यश्रवणकीर्तनः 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 उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर् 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 जितमन्युर्भयापहः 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 चतुरस्रो गभीरात्मा चतुरश्रो गभीरात्मा चतुरश्रो गभीरात्मा विदिशो व्याधिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः